नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषामपि स्वागतम्। आगच्छन्तु संस्कृत सम्भाषणस्य अभ्यासं कुर्मः। मान्ये जलम् आवश्यकम्। आगच्छतु। काफी आवश्यकम्? मास्तु मास्तु। चायम् आवश्यकम्? मास्तु। किम् आवश्यकम्? जलम् आवश्यकम्। स्वीकरोतु। किञ्चित् आवश्यकम्? आम्। स्वीकरोतु। पुनः किञ्चित्? मास्तु मास्तु, पर्याप्तम्। पर्याप्तम्। धन्यवादः। स्वागतम्। धनम् आवश्यकम्? धनम्। धनम् आवश्यकम्? मास्तु अधनम्। धनम् आवश्यकम्? धनं मास्तु। चाकलेहः आवश्यकः? चाकलेहः आवश्यकः। मिष्टान्नम् आवश्यकम्? मिष्टान्नं मधुरम् आवश्यकम्? मधुरम् आवश्यकम्। किम् आवश्यकम्? मधुरम् आवश्यकम्। शिक्षणम् आवश्यकम्? शिक्षणम् आवश्यकम्? मास्तु मास्तु, शिक्षणं मास्तु। संस्कृतम् आवश्यकं वा? संस्कृतम् आवश्यकम्। धनम् आवश्यकम्। वस्त्रम्? जलम् आवश्यकम्? जलं मास्तु। ताडनम् आवश्यकं वा? मास्तु ताडनं मास्तु। वस्त्रम् आवश्यकम्। धनम् आवश्यकम्। कोलाहलः मास्तु। द्वेषः मास्तु। द्वेषः मास्तु। इदानीम् एकम् अभ्यासं कुर्मः। रोहिता भवान् आगच्छतु। अहं भवतः युतकं वदामि, भवान् मम युतकं वदतु। सर्वे वदन्तु रोहितस्य युतकम्। अस्तु, भवतः युतकम्। मम युतकम्। रोहितस्य युतकम्। भवतः कर्णः। मम कर्णः। रोहितस्य कर्णः। भवतः नासिका। मम नासिका। रोहितस्य नासिका। समीचीनम्, गच्छतु। सुनीते भवती आगच्छतु। अहम् भवत्याः आभूषणं वदामि, भवती मम आभूषणं वदतु। भवन्तः सुनीतायाः आभूषणम् इति वदन्तु। अस्ति वा? भवत्याः आभूषणं। मम आभूषणं। सुनीतायाः आभूषणं। भवत्याः घटी। मम घटी। सुनीतायाः घटी। भवत्याः केशः। मम केशः। सुनीतायाः केशः। साधु साधु। पुनः एकम् अभ्यासं कुर्मः। कः कस्य मित्रम् अथवा का कस्याः सखी इति भवन्तः वदन्तु। उदाहरणं वदामि, रोहितः अभिषेकस्य मित्रम्, सुनीता प्रियांकायाः सखी। इदानीं भवन्तः वदन्तु। कृष्णः वदतु। रोहितः अभिषेकस्य मित्रः। मित्रम्। रोहितः अभिषेकस्य मित्रम्। उत्तमम्। मधुरा श्रुत्याः सखी। उत्तमम्। इदानीं वयं बहुवचनस्य अभ्यासं कुर्मः। छात्रः छात्राः। दन्तकूर्चः दन्तकूर्चाः। दन्तकूर्चः दन्तकूर्चाः। उत्तमम्। चषकः चषकः चषकाः चषकाः। चषकः चषकाः।
बालकः। बालकाः। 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 सैनिकः। सैनिकाः। उत्तमम्। वृक्षः। वृक्षाः। छात्रा। छात्राः। पत्रिका। पत्रिका। पत्रिकाः। पत्रिका। पत्रिकाः। सिक्तवर्तिका। सिक्तवर्तिकाः। पेटिका। पेटिकाः। पेटिका। पेटिकाः। उत्पीठिका। उत्पीठिकाः। उत्पीठिका। उत्पीठिकाः। लेखनी। लेखन्यः। लेखनी। लेखन्यः। लेखनी। लेखन्यः। लेखनी। लेखन्यः। अंकनी। अंकन्यः। अंकनी। अंकन्यः। घटी। घट्यः। घटी। घट्यः। कूपी। कूप्यः। कूपी। कूप्यः। पर्णम्। पर्णानि। पर्णम्। पुस्तकम्। पुस्तकानि। पुस्तकम्। पुस्तकानि। कंकणम्। कंकणानि। कंकणम्। कंकणानि। फलम्। फलानि। संगणकम्। संगणकानि। संगणकानि। संगणकम्। संगणकानि। छात्रः अस्ति। छात्राः सन्ति। छात्रा अस्ति। छात्राः सन्ति। दन्तकूर्चः अस्ति। दन्तकूर्चाः सन्ति। दन्तकूर्चः अस्ति। दन्तकूर्चाः सन्ति। दन्तकूर्चाः वदन्तु। दन्तकूर्चाः। दन्तकूर्चाः सन्ति। दन्तकूर्चाः सन्ति। चमसः। चमसः अस्ति। चमसाः सन्ति। अंकनी। अंकनी अस्ति। अंकन्यः सन्ति। अंकन्यः सन्ति। अंकनी अस्ति। अंकन्यः सन्ति। पर्णम् अस्ति। पर्णानि सन्ति। पर्णम् अस्ति। पर्णानि सन्ति। अहम् एकवचने वदामि, भवन्तः परिवर्तनं कुर्वन्तु। वृक्षः अस्ति।
वृक्षाः सन्ति बालकः अस्ति बालकाः सन्ति गायकः अस्ति गायकाः सन्ति लेखकः अस्ति लेखकाः सन्ति आपणः अस्ति आपणाः सन्ति बालिका अस्ति बालिकाः सन्ति पत्रिका अस्ति पत्रिकाः सन्ति पत्रम् अस्ति पत्राणि सन्ति पत्रम् अस्ति पत्राणि सन्ति पुष्पम् अस्ति पुष्पाणि सन्ति मन्दिरम् अस्ति मन्दिराणि सन्ति फलम् अस्ति फलानि सन्ति पर्णम् अस्ति पर्णानि सन्ति अङ्कनी अस्ति अङ्कन्यः सन्ति अङ्कनी अस्ति अङ्कन्यः सन्ति लेखनी अस्ति लेखन्यः सन्ति लेखनी अस्ति लेखन्यः सन्ति इदानीम् एकम् अभ्यासं कुर्मः बालिकाः सन्ति बालकाः सन्ति बालकः एकवचनवाक्यं वदति बालिकाः बहुवचनरूपं वदन्ति तस्य वाक्यस्य बहुवचनरूपं वदति बालिका एकवचनं वाक्यं वदति बालकाः परिवर्तयन्ति अस्तु वा अस्तु वदतु बालिका अस्ति उत्तमम् पुस्तकम् अस्ति पुस्तकानि सन्ति वृक्षः अस्ति वृक्षाः सन्ति लेखनी अस्ति लेखन्यः सन्ति पत्रिका अस्ति पत्रिकाः सन्ति घटी अस्ति घट्याः सन्ति उत्तमम् साधु साधु कृष्ण उत्तिष्ठतु सः छात्रः ते छात्राः सः छात्रः ते छात्राः सः पुरुषः ते पुरुषाः सः कः सः पुरुषः ते के ते पुरुषाः कः पुरुषः सः पुरुषः हस्तं दर्शयन्तु सः कः सः पुरुषः कः पुरुषः सः पुरुषः ते पुरुषाः ते के ते पुरुषाः के पुरुषाः ते पुरुषाः के पुरुषाः ते पुरुषाः अक्षता उत्तिष्ठतु बालिका बालिकाः सा बालिका ताः बालिकाः सा पेटिका ताः पेटिकाः सा का सा पेटिका ताः काः ताः पेटिकाः का पेटिका सा पेटिका सर्वे हस्तं दर्शयन्तु का पेटिका सा पेटिका काः पेटिकाः ताः पेटिकाः उत्तमम् तत् चित्रम् चित्रं तानि चित्राणि तानि चित्राणि तत् किम् तत् चित्रं तानि कानि तानि चित्राणि समीचीनम् ते वृक्षाः एते छात्राः
एते वृक्षाः ते छात्राः एते के ते वृक्षाः एते के ते वृक्षाः उत्तमम् एते छात्राः ताः घट्यः एताः बालिकाः एताः घट्यः ताः बालिकाः एताः घट्यः ताः बालिकाः एताः काः ताः घट्यः काः घट्यः ताः घट्यः एताः काः ताः घट्यः बहु समीचीनम् ताः घट्यः एताः बालिकाः तानि फलानि एतानि पुस्तकानि तानि पुस्तकानि एतानि फलानि एतानि फलानि एतानि कानि तानि फलानि एतानि कानि तानि फलानि साधु साधु भवान् बालकः भवन्तः बालकाः भवती बालिका भवत्यः बालिकाः अहं भारतीया वयं भारतीयाः वयं के वयं भारतीयाः वयं के वयं भारतीयाः अहं देशभक्ता वयं के वयं देशभक्ताः वयं के वयं देशभक्ताः भवन्तः बालकाः भवन्तः के वयं बालकाः भवन्तः के वयं बालकाः भवत्यः बालिकाः भवत्यः काः वयं बालिकाः भवत्यः काः वयं बालिकाः समीचीनम् भवान् भवन्तः भवती भवत्यः अहं वयम् अहम् एकवचनं वदामि भवन्तः बहुवचनं वदन्तु एकम् अभ्यासं कुर्मः अहं भारतीया भवन्तः के वयं भारतीयाः अहं देशभक्ता वयं देशभक्ताः अहं राष्ट्रभक्ता वयं राष्ट्रभक्ताः अहं चतुरा वयं चतुराः अहं मूर्खा वयं मूर्खाः वयम् इदानीम् अतिसरलां रम्यां कथां शृणुमः एकां कथां वदामि कश्चन वृद्धः अस्ति सः बहु निःशक्तः तस्य शक्तिः नास्ति जीर्णं शरीरम् अस्ति चलितुं न शक्नोति सः बुभुक्षितः अस्ति सः एकं वनं गच्छति वने सर्वत्र भ्रमणं करोति खादितुं किमपि लभ्यते वा इति सर्वत्र भ्रमणं करोति सः एकं वृक्षसमीपं गच्छति वृक्षं पश्यति उत्तमानि फलानि सन्ति किन्तु फलानि उपरि सन्ति सः वृद्धः चिन्तयति फलानि उपरि सन्ति अहं निःशक्ता अस्मि कथं प्राप्नोमि किं करोमि
इति चिन्तयति। वृक्षः उन्नतः अस्ति, अहं निःशक्तः अस्मि, आरोहणं कर्तुं न शक्नोमि, किं करोमि, कथं फलं प्राप्नोमि इति चिन्तयति। वृक्षस्य उपरि वानराः सन्ति, वृद्धः एकम् उपायं करोति, एकं शिलाखण्डं स्वीकरोति, शिलाखण्डं उपरि क्षिपति, वानराः कुपिताः भवन्ति, फलानि अधः क्षिपन्ति, वृद्धः सन्तोषेण फलं सर्वं खादति, बहु सन्तुष्टः भवति। कथायाः अर्थं ज्ञातवन्तः? आम् ज्ञातवन्तः। धन्यवादः, नमो नमः।